श्रीमद्भगवद्गीतैः पदिनेलाम् अध्यायं श्रद्धात्रयविभागयोगम् अर्जुनो वाचां ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः देशां निष्ठातु का कृष्णः सत्त्वमाहोरजस्तमः श्रीभगवानुवाचा त्रिविधा भवति श्रद्धा देहिनां सास्वभावजा सात्विकी राजसी चैव तामसी सेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषो यो यच्छ्रत्स एव सह यजन्ते सात्विका देवान् यक्षरक्षांसिराजसाः प्रेतान् बोधकानां चायी यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते एतपोजनाः तं वागङ्कारसंयुक्ताः कामराग बलान्विताग कर्षयन्त शरीरस्थं भूदक्राममसेतसः मा चैवान्तक्सरीरस्तं तान्विद्या सुरनिच्छयाम् आहारस्त्वभि सर्वस्य त्रिवितो भवति प्रियः यज्ञस्तपस्तथा धानं तेषां पेतमिमं शृणुम् आयुक्सत्त्वफलारोक्यसुगप्रीतिविवर्धनाः रस्यात्स्निग्धाथिरा हृद्ध्या आहारसात्विकप्रियाः कट्पं लवणाष्ण दीक्ष्णरु आहार राधस श्रेष्ठा दुःखसोगामयप्रदाग यादया यादयामङ्गदरसं भूदिपरशु कर्युषितं च उच्छिष्टमपि सा मेध्यं भोजनं तामसप्रियम् अपलाहां क्षिभिर्यज्ञो विधिदृष्टो ययुज्यते ये यष्टव्यमे वेति मनः समादाय स सात्विकः अभिसन्थायतु फलं तं प्रा तं पार्थमपि सैवयतु इद्यते परश्रेष्ठतं यज्ञं विद्धिराजसं विधिहीनम् मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिसक्षति देवत्विजगुरुप्र प्राज्ञ पूजनं सौसमार्जवम् ब्रह्मच्चर्यमहिंसा च शारीरं तव उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहिदञ्च स्वाध्यायाप्यसनं चैव वाङ्मयं तव उच्यते मनःप्रसादकसौम्यत्वं मौनमात्मविनिग्रहः भावसं शुद्धिरित्येतपो मानसमुच्यते श्रद्धया परया तप्तं तपस्त त्रिविधं नरैः अपलाकाङ्क्षिभिर्युक्तैः सात्विकं परिसक्षति सत्कारमानपूजार्थं तपोथं फेन चैवयत् क्रियते तदि तदिह तदि प्रोक्तं राजसञ्चलमध्रुवं मूढग्राहीनात्मनो यत् पीठया क्रियते तपः परस्योत्साधनार्थं वा तत्तामसमुदाकृतं दातव्यमिति दीयतेनुपकारिनी दीयतेऽनुपकारिणि देशे काले च पात्रे च स्मृतं यत्तु तु यत्तु यत्तु प्रत्युपकारार्थं फलमुत्तिच्य वा पुनः दीयते च परिक्लिष्टं धत्तानं राजसंस्मृतम् अदे च काले यद्धा न भात्रेभ्यच्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाकृतम् ओं तत् सति सतिति निर्देशो ब्रह्मणस्त्रिवित ब्राह्मणास्तेन वेदा च यज्ञा च विहिता पुरा तस्मादोमित्युदाहृत्य यज्ञतानर्थवक्रियाः प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनां तदित्यनपसन्ताय फलं यज्ञतक्रियाः दानक्रिया च विविधा क्रियं ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रचस्ते कर्मणि तथा युज्यति यज्ञे तपसितानि च स्थिति सतिति सोच्यति कर्म चैव तदर्थीयं सदित्येवपि दीयते अश्रद्धया हुतं तत्त्वं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः